दशकं 12 नारायणम् अखिलगुरु भगवन्नमस्ते सर्वत्र नाम संकीर्तनं गोविन्दा गोविन्दा स्वायम्भुवो मनुरतो जनसर्गशीलो दृष्ट्वा महीम् असमये सलिले निमग्ना सृष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोजभवकल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगं व्यचिन्तीत् हा हा विभो जलमहं न्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणं यतोऽस्य नासापुटात् समभवः शिशुकोलरूपी अङ्गुष्ठमात्रवपुरत् पतितः पुरस्तात् भूयोत कुम्भिसदृशः समजृम्भथास्त्वम् अभ्रे तथाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरतां विधिरगात् सहसोनुभिः स्वैः कोसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेद् अजितस्य मायात् इत्थं विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जितघोरघोरं तं ते निनादमुपकर्ण्य जनास्तपस्थाः सत्यस्तिशाश्च मुनयो नुनुवुद्भवन्तं तत्सूत्रहर्षुलमनाः परिणत्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्र विधूतरोमा प्रोक्षिप्तवालधिरवान्मुखघोरघोणः तूर्णप्रधीर्णजलदः परिघूर्णदक्ष्णा स्तोत्रन्मुनिशिशरयन् नवतेरित्थत्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कुलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्तान् आकम्पयन् वसुमतीमगवेशयस्त्वं दृष्ट्वा तदैत्यहतकेन रसातलां ते संवेशितां झटिति कूटकिटिर्विभो त्वम् आपातुकान् विगणय्य सुरारिखेटान् दंष्ट्राकुरेण वसुधामदधासलीलम् अभ्युद्धरन्नथ धरां दशनाग्रलग्ना मुस्ताङ्कुराङ्कित इवाधिकपीवरात्मा उद्धूतघोरसलिलाज्जलधेरुधञ्चन् क्रीडावराह वपुरीश्वर पाहि रोगात् नारायणम् अखिलगुरु भगवन्नमस्ते सर्वत्र नाम संकीर्तनं गोविन्दा गोविन्दा।